कश्चन महावृक्षः आसीत्। तत्र काकः काकी च वसति स्म। तस्य एव वृक्षस्य कोठरे कश्चन कृष्णसर्पः अपि वसति स्म। कृष्णसर्पः काकस्य शावकान् खादति स्म। एतेन काकः काकी च महत् दुःखम् अनुभवतः स्म। एकदा काकः तस्य मित्रः शृगालस्य समीपं गत्वा तस्य दुःखस्य कारणम् उक्तवान्। शृगालः एकम् उपायं सूचितवान्। तद् श्रुत्वा काकः बहु सन्तुष्टः। काकः उड्डयित्वा नगरं गतवान्। तत्र सरोवरे राज्ञी तस्याः सख्यः च जलक्रीडा कुर्वन्ति स्म। तत्र तटे तासाम् आभरणानि वस्त्राणि च आसन्। काकः तत्र एकं कण्ठहारं स्वीकृत्य अरण्याभिमुखं प्रस्थितवान्। तद् दृष्ट्वा राजभटाः काकम् अनुसृतवन्तः। काकः तद् कण्ठहारं सर्पस्य कोठरे स्थापयित्वा अन्यत्र गतवान्। तद् हारं स्वीकरणसमये राजभटाः सर्पं मारयित्वा हारं स्वीकृत्य गतवन्तः। अनन्तरं काका काकी च सुखेन जीवन्ति स्म।